शिवा पार्वती देवी नमः। महारुद्र त्रयंबक वाणेश्वराय नमः। माता पार्वती देवी नमः। ओम शिव शंकर महादेव शंभो मृत्युंजयाय नमस्तुते। अमृतभोजनाय परितुष्ट महारुद्राय नित्यं प्रज्वलं चैव दानं सदानवगन्धनमुद्रा अमृतीकरणं महामुद्रा। ॐ परमीकरणाय शिवभ्यो नमः। महारुद्राय नमः। मृत्युंजयाय नमः। नित्यं प्रज्वलं चैव ताडन सदानवगन्धनमुद्रा अमृतीकरणं महामुद्रा। परमीकरणानि आसन पदासन पाद्यार्घ्य गन्ध पुष्प धूप दीपामृत भाण्ड नैवेद्याय स्वाहा। मृत्युंजय नैवेद्यं स्वधा नमः। हे नैवेद्यार्थपदे आचमनीय स्वधा। अमृतापिस्तर नमः भव त्रयंबकाय महारुद्राय शिवशंकर कैलासपति मृत्युंजयाय मम यजमानाय आत्रेय सगोत्र श्रीमान प्रदीप्त चंद्रदेव श्रमणानं धर्मपत्न्याय त्वं नियमित जातद्विहानं एतकर्मणे आयुष्मान गर्भपुत्र शिव प्रसाद जात कुमारस्य अस्य ॐ भूर्भुवः स्वः लौकिक। ज्योतिर्मयी। ज्योतिर्मयी देवनायतादि देवेन्द्र जात देवेन्द्र कुमार तुभ्यानं एतानि विस्मय जात चरणदिदानि वयो जात कुमारस्य सर्वे नवग्रह एकादशस्था पूर्ण फलदा भवन्तु। महारुद्र शम्भु त्रयंबक ददामहे सुगन्धि प्रतिवेदना उर्वारुकमिव बन्धनात् अमृतमृत ॐ मृत्युञ्जयाय नमः शिवाय। ध्याये नित्यमहेशरजतगिरिनिवो चारो चन्द्रावतसं रत्नाङ्गज्वलाङ्ग परशुमृगवरा द्वितीयहस्ता प्रसन्नां पद्मासिन समन्तातस्तुतमरगणे व्याघ्रं कृदेवता विश्वास विश्ववन्द्यं निखिलभयहरो पञ्चवक्त्राय त्रिनेत्र। ॐ नमः शिवाय। वन्दे नागेन्द्राय त्रिलोचनाय भस्माङ्गराय महेश्वराय नित्याय सुधाय दिगम्बराय तस्मै नगराय नमः शिवाय। ॐ मन्दाकिनी चर्चिताय मन्देश्वर महेश्वराय मन्दारपुत्रबहुवृद्धपूजिताय तस्मै मकराय नमः शिवाय। शिवाय गौरीवराजवृन्द हृद्याय गद्यधरनाशकाय श्रीनीलकण्ठाय वृतवत्सजाय तस्मै दिकराय नमः शिवाय। वसिष्ठकुम्भोदवभोग्यमान मुनीन्द्रदेवार्चितशिखराय हे चन्द्रार्कवैश्वानरविभूषणाय तस्मै मकराय नमः शिवाय। यज्ञस्वरूपाय जटाधराय पिनाकहस्ताय सनातनाय दिव्याय शिवाय दिगम्बराय तस्मै मकराय नमः शिवाय। वृतवाय नमः। महारुद्र श्री शंभो मृत्युंजयाय ॐ नमः शिवाय, नमः शिवाय।